ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपोरय नमः ीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पुरय नमः कुबीराय अष्टलक्ष्मी मम गहि धनं पुरय पुरय नमः ॐ हीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहि धनं पुरय पुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय पुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पो पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं तुरयपुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम धनम् धनं पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम धनम् धनं पुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरयपूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पोरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपोरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहिधनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम धनम् धनं पुरयपुरय नमः ष्टलक्ष्मी मम ग्रहि धनं पुरय पुरय नमः ॐ श्री श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपूरय नमः ॐ श्रीं अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुवीराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुवीराय अष्टलक्ष्मी मम ग्रहि धनं पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरयपोरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपोरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपोरय नमः ॐ ह्रीं श्रीं श्रीं कुबेराय अष्टलक्ष्मी मम न अष्टलक्ष्मी मम गहि धनं पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहि धनं पुरयपुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम धनम् धनं उदयपुरय नमः ॐ हीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम धनम् धनं उदयपुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरयपूरय नमः ॐ श्रीं क्रीं श्रीं कुवीराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपोरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहि धनं पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहि धनं पुरयपुरय नमः मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गये धनं पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पूरय पूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पूरय पूरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय पुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहि धनं पुरयपुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ कुबीराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहि धनं पुरयपूरय नमः लक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्लीं श्रीं कुबेराय अष्टलक्ष्मी मम गहे धनं पुरयपुरय नमः लक्ष्मी मम ग्रहि धनं पुरयपूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपोरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ हीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुवीराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय पुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पोरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरयपोरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहे धनं पुरय पुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं श्रीं कुवीराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम धनम् ग्रहिधनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम धनम् धनं पुरयपुरय नमः अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबीराय अष्टलक्ष्मी मम ग्रहि धनं पुरय पूरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहि धनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनं पुरयपुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनं पुरयपुरय नमः